श्रीशिवलीलामृत अध्याय आठवा गणेशाय नमः जय जय शिव मूर्ति वेद वेदवन्द्य तु चक्रवर्ती शिव योगी रूपे भद्रायु निधि प्रकट भोळाचक्रवर्ती शिवयोगिरूपे भद्रायुप्रवती आगादनिति प्रकटबीले सुजिराम्बले विश्वव्यापका सूतसाङ्गशौनकादीका भद्रायूसी शिवकवचदेखा श्रीगुरुने शिकबिले मृत्युञ्जयमन्त्र उत्तम सर्वम् विचरिचिले भस्म रुद्राक्षधारणसप्रेम करीभद्रायुपायतो एकशङ्क उक्तमयेत याचानादिशत्रुहोतिमुरचीत खड्गभिसले अद्भूत त्रिभुवनाथ ऐ सेनाहिके ते शस्त्रशत्रुते दाविता नग्न जाति एकदास भस्म होमौन द्वादशसहस्र इभ बलगहन तत्काल विजले कूपेण देने शिवाचिधूत धनि होय ऐश्वर्यवन्त आयुरारोग्यविख्यात दर्वयात् श्रेष्ठतु चिरकालविजयी होनि सन्तोषरूपे पाणिमेदिनि निष्कामताने करोमि मा देवलत्रिभुवनि कीर्तिघोष भाग्यलक्ष्मि असो तसतनि भूतकारुण्यलक्ष्मि हृदय भवनि दानलक्ष्मी ये मोनि करकमयिराहु सदा सर्वाङ्गी वसो लक्ष्मी सौम्य गौरदण्डी लक्ष्मी उत्तम दिगन्तरी किर्ति परम सर्वदायि वसो तुजि लक्ष्मी खड्गाद्रि वसो लक्ष्मी सदा वसो विद्यालक्ष्मी विलसो सर्वदा हि तु ऐशेषयोगि बोलोन देखे पागला भद्रायु सुमति गुरु चरण सर्वदाहि न विसम्पति शीघ्रे चा पिता निरुति दाशार्देशिं चा नृपति वज्रबाहु महामति शत्रु चा मगध मगधदेशाधिपति हे वरथ देने देश नागलिलासमस्त धन धन्य हरिणी नेत सर्वकरित गोहरण स्त्रिया पुरुष धी समस्तराजग्रामवेष्ट वज्रबाहु युद्धकाले दश दिनपर्यन्त हा हि कलाशत्रु बहुत मघजाति धरो निति बान्धि आकर्षणि वज्रबाहु के अमात्य धरोन धरन देहितालबिले बान्धोन् सर्वग्राम प्रजा लूटोन् राजस्त्रिया ध्येया ऐषे हरोणी समस्त धेणी कालिदा हेमरथ वज्रबाहु शचीबांसहित नागे पुरे पहातसे पुत्राणबन्धो बह्मास कोणकैवारिह समयास अन्यपहावि कपनाशीयास सोढवीलकोणदुःखार्णवी दोसमाचारपळलहद्रायुषि कीशत्रुनीति चितयासि गुरुस्मरण करुणि मानसि अङ्गीकवचले मृत्युन्दयमन्त्रिकर्चले भे गुणी नमस्कारि मणि माते बहुत ग्राम हरिणि पितयात नेत तरिणी गुरुदात तुझासुत संभारि न समस्ता ते माते तुजा सुकृते करुण कृतान्तसमरीकरिण चूरुण पृथिवी च राजेटि जिटि धरुण आनीन कृषियादर्षा निर्दोषयशाता ध्वज उभावीन आदते रपुञ्ज शरत्कालिता विजराज सोज्ज्वल जयि सासो भवत पुत्र सुनय सुनज वीर सर्वाता सर्वा कामाघकारी पुत्र तैते दोघे धावति इह आहे कोणते कांतारी शोभित धावति दोभिके सरि हि जनक जेते कैवारि लघु कूश पुत्र जयते पाणिक्रन्ति भूमि सत्वर शोभति धाकुटे वये किशोर दवयते कोऽपि शत्रुञ्जय भार जह्मणारे गर्जिन् गर्जिन्नले भणति उभे रहारितस्कर समस्त वज्रबाहुमैशि दिव्यवस्तचोरोणि नेताकरितशिक्षाला विनतुम्मा ते तत्क्रान्ति हेति शिक्षादान करचरण ये निवढा कर अन्याय करुण कैशिवासी न गालतुम्मे अवघेमाधारे दव पाहति तव दोहे जिशोरधावति भणति एक रमापति एक उमापवति एति निजभक्तकैवारे एकमृगाङ्क एकमित्र एकवशिष्ट एकविश्वामित्र एकवासुकी एक भोगिन्द्र एक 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 तेयि दोषे भासति असङ्ख्यातसोणिकी बाण जैषाधारावरषेभवन वीरखीळे सम्पूर्ण मयुरा ऐषे दीशति परतये शत्रुञ्जय भार वरसती शस्त्रात्रे समग्र वाद्ये वादति भयङ्कर तेनेतिशा व्यापिया तो ो जलजवादनिला अद्भूत धाके उर्गी डलमळीत पाताळीपणिनाथ कुंभिनीते दिशा कोण्डल्या समस्त दिग्गजथरथरा कापोत शत्रुपैले मुरुषीत ऋते रथ धावति रथ रथघे मोनि गोनि दोहे आरुडले ते सणनि चापि बाण लावूनि चोरिति प्रलय वीर बहुत संभारागम वेद वज रथ भद्राविभोगते हो निरत कैवारियाकुला मनमोनी वाजुनियादळ भद्रायू भोगते मिळाले सकळ म्हणती हा कैवारी हा वेळ आला न कळे कोठोनी पाठीरा कडे खोनी समरथ वीरा बळ चढले अद्भुत हेमरथा सेनाबूत संहारिनी वज्रवाहु सहित वज्रवाहु सहित प्रधान प्रधाने पाहति दुरु भणति त्रिपुरारि मुरारि दोविगन किशोर देशे पातले हे का गुरुणे शिकविशे दोघाञ्चि विद्यासमान मुख्य राजनन्दन बे कोणी नेह वाटतो को नाहेतन कले स्वच्य मत बाटति परमाप्त हृदी धरुणी यथार्थिले घोरान्दररण रक्तपूरकालिवेण वज्रबाहुदून् प्रधानासहितपाहत ते अनिवार भद्रादुसामार शत्रुकेले चिह्माजरजर समरभूमिमाजलि छोर बाणी अम्बर कुण्डले नैषे दे कुणि हे मरथ लोटला तिहाकृतान्दवत दोभान्ति युद्ध अद्भूत चारघटिकादाहली शत्रुधरधरादावत भनति भीमकी हनुमन्त किंवाल आलरेवती नाथ मुखनाङ्गरके गुनि शत्रुता देभुनि उद्गरसभूत भद्रायूनि श्रुयोगि दत्त भड्गकाहिले तेज अद्भुत सहस्रमारदण्डा समान कालाग्नीची जिह्वा गराळ की बरळय विदांसा मेळ की काल सरपाची गरळ ते झळकतसे ते सहस्त्र झळकता ते डाळ माग धडळ भस्म झाले सगळ मागे होता हे मरत तत्काळ समाचार कृत दासला की काळ शस्त्र घेता हाती देखताची दळे संहरती मग पडला पवनगती उरल्या दळा समभीत ब्रधाना सहित वज्रबाहुशी टाकून पळती शत्रु घेतले रान ते देखोन धरिला धावून हे मरत धरिला तो धुड केशी ओढुनी पाडिला भूमीशी लक्ता प्रहार ते तारुदय देशी ओकित भडफडा रति बांधिला आकर सोन मन्त्रिप्रधानमुख शरी अर्धखण्ड अर्धनिशी भून् माघार संपूर्ण काजश्रिया अपारकोश धनघेत शिरो न ते थवा देश नागविलाहो ता सकल वस्तु मात्र आन विला तत्काल गोभारत विलासकल पिला अमात्यसमवेत सोडकोणिपायी वज्रबाहुहोयलता त्यागकटे पाहुनी नयनी लोटन्या अश्रुधारा तु कोण आहिष साङ्गकुमारा मद अपय समुद्रा तु न त्वरा कालिले उडिघालि जगता शत्रुदावाग्नीत वर्षनागी जलदभूत मदवाटे तु कैलासनाथ बालवेषु आलाति की वाटे वैकुण्ठनायके रुबे धरिणी बालनाञ्चि कौतुके की सहस्राक्षे येणि ऐके केले धावनि वाटपते जगलराजस्त्रियाधावो न उदरि न उद उदरिति मुखावरूनी लिम्बलो न भणति बालातुलवरूण दारु ओवाळु न सर्वहि भद्रायुभणे नगरात् कलाशत्रुघे गुनि समस्त बन्दिहालुनि रक्षाभूत परमयत्ने करोमि या नगरादपिता ने मुनि वैजलिलादिव्यं माधवनि जयवाद्यन्ताध्वनि अपारवाजुलागला नगरशृङ्गारिले एकसहरा रसिभरुनि माटिकी शदकरा नगर नगरजनधावती करा वज्रबाहुचि भेटादया वज्रबाहुमणि जने विले धारून् कैवार्या चरण धरा गावद्राविभे पितया लुण शत्रु करा बहुत बहु जतन दिवसामि यीन परतो नीता ना तु निकोण कलेल सकल वर्तमान ऐसि बोलो निदोघे कनरथारुड पैधाले मनो ये के चरण मगति करुणि लिम्बलोन् सुखादे पूर्णपद्माकर असौ ह्यागरी शिवयोगि दयाघन चित्राङ्गदशिमन्ती भेतोन जन्मादारभ्य वर्तमान यांसि साङ्गे भद्रायि चे पिता पुरुषार्थ केलतो ऐकिलाकी समस्त तुम्भिकराबागामात् कीर्तिमादिनि दे गुनीयाम् ऐकता ऐषा मधुरीमीआित्रा दृढरिति चरणी मोडोपचारे भणकी तुषे वचन प्रमाण वराणा वा आकाशी आहे लग्न मगजार वाहनी पाटरून विसलि वैश्यनगरा प्रति शुनयपुत्रासहित समग्र नानासम्पत्तिघूनकार लग्नासिता लीला बदमाकर वद्धे अपारवागती भद्रायु वैसला सुखास्वनी तैसीतमादा शिदिका शिदिकायानी चित्रंगतसं सामुराये ओनी घेवो निगेला मिरवीत वरभावु नियन ततस्त मनती खासया या पुडे रतिनास पृत्वीचे राजे समस्त आनविले लगनासी त्यात वज लघ्नालादिपातला त्वरि वराकडे पाहि साधरे तवतो तु कैवारि ओळखिला पायत्याचे धरावया धाविन्नला भद्रायूने वरचावरी धरिला आलिङ्गन देता वेळो वेळ कण्ठदाटले उभय नयनी खालिया विमला विमलाम्बुधारा बुधारा करिती येर येरा मगवज्रबाहुगुसे वरा देशतुरा कवन साङ्ग फेडि संशय तत्त्वता साङ्ग कवन माता पीता गोत्र गुरु आता सर्व साङ्ग मदपति मगभद्रायुणि ये कान्ति नेमुन साङ्गितले साध्यन्त वरतमान हा शिव योगी पूर्ण उपासना शिवाची अनन्त पुण्यकोट्यानुकोटि शिवयोगिहाशिहो यभीति तो साक्षात् दुरजति त्याके चरित्रगान् मगते सुमति प्रकराणि भेटदि कान्तिमे मूनि वज्रबाहुखालते पाहूनि हृदनकरीते धवा भरी ऐसी निधाने वरिष्ठे न्याघोरबनीकिनष्टे मदये वदान्यायिकोटे पृथ्वी शोभितानसिल सुमती मागिल दुःखत आठ रडे सदगतीत मनीष वियोगी गुरुनाथ तेन कृतार्थके जल मगसि मन्दिनी चित्राङ्गता उभयतांशि करुणी ऐच्यवाद वज्रबाहुबोले सदगत धन्यसुमतीरान्तु बिन्दुता सिन्धो गरुण मदत्वा दाविला आनोन् सर्षफ कनकाद्रीहोन् श्रेष्ठकेला गुणकरिते स्वामाधा केला उद्दार कैसा पुत्र हे राज्य तुझे च समग्र सूता सहित त्वा विरले ऐषे बोलो नीकरित वज्रबाहुबाहेरयेत भद्राजुधात ष्टङ्गे न वितपितयाते वज्रबाहुदेत आलिङ्गन जे विभेटि शिव आनीषदान किवाचस्पति आनी कच निदान संजीवनी साधिता आलिङ्गति मस्तक अवघ्रानून धडकलि सप्रेम वैसदिला अङ्कागरि कीर्तिमालिनि स्नुषा सुन्दरि दक्षिणाङ्की वैसदि तव राजे समस्ताश्चर्यकरि धन्यवज्रबाहो नृपति मगपदमागरसुनयया प्रति भद्राजिभेटरी पितयाते गगनीन समाजिरम्भानन्द ऐषा भालाकणामोद मघचारी दिवसतानन्द ङ्गलग्नधाले आन्दनधिजले अपार दोनलक्षवाजी अयुत कुण्डर दास दाति भाण्डार भरुणि द्रव्य सदेघुनि पद्मागरासहितजनकजननि निज निज नगदा ते केचनि जातिहाली ते समा गगनगरभीन समाये हरित ऐषे माता मातापितयां विधाले सुख पट्टराणि सुमति लेख केले आधीन सर्वतिका, मग सकल सोडोन, प्रतिवर्षी करभार मोन करुणी आपणा आधीन जीवदानधितया भद्राजुऐषा पुत्र प्राप्त होय असल्या पुण्य बहुत जरी जन्म जन्य हिमनगज हिमनगज मात तुजिला अकेल प्रेम भरि स्त्रीपतिव्रताचतुल सुंदर पुत्रपण्डितसौ पवित्र गुरु सर्वज्ञ उदार खोर पर्वदत्ते प्राप्तौ मगत्या छत्र वज्रबाहु उभ उभूमि सत्वर श्री सहित तप अपार हिमकेतारिकैताधा कैताशिव आराधन त्रिकालज्योतिर्लिङ्गाचे पूजन भावि बहुत दीन राज्यगरित पृथिवीके शिवकवच भस्म धारण रुद्राक्षमहिमा अपार पूरण धन्य गुरुशिवयोगि सुन शिष्यभद्रायु धन्यतो असो भद्रायु रूपनाथ कीर्तिमालिनी गमवेत् कालिलावन विहारार्थ अवलोकितवनश्रियेते छायासघनशीतळ पाटवाहती जल निर्मळ ते ते सूर्यमण्डल वरी कदापि नारळी केळी पोफळी रातान्दण मलयागर सुवासचंदण अशोक वृक्ष खरजुरी सभन आंबे जांभळी किरणिया वटविंपळ कडवे निंब डाळिंब सेवरी मंदार गदंब अंजीर औदुंबर बरी भद्र नभ भेटीत गेले गगनमार्गी चंपक मोगरे जाणी जुई मालती सेवन्ती बकुलठायि शतपत्र जपा अगस्ति वृक्षपाहि विष्टोनि वरिताले कनकबेली नागबेली परिकर बोह नाना नानालता सुवासकर द्राक्षदीप द्राक्षकरु सुन्दर दोलती दोलतीफलभारी बधके चातक मयूर कस्तूरि मृगजवादी मारजार चक्रवागनकुलमराळवरिकर सरोवरतिरी क्रीडति अशोतया वनात् कीर्तिमालिनी समवेत क्रीडत असता अकस्मात् एक अपुरवरतले दूरवरीभद्रालु विलोकितस्त्रीपुरुषगेति धावत ऊर्ध्व करो निर्घस्वरे बोभाति पाटिलागला महाव्याघ्र आक्रोश बोभात मणे नृपा स्त्रीपतिव्रता मागे सुमारराजि गजगजो निधा नृप ओहिला चाप तवतो व्याघ्रतालरूप रूप सिनेत धरुण्या राये शरसोडिले बहुत परितो न गणितैषाची जात विदुवैशेषु अङ्गिभे दिवेतदाच दिनि कन्दरे कोलाण्डून्

धाव धाव हे जगति नाथ धिक सुजीवस्त्रे समस्त्र खड्गजरस गुरुमे भे द्वादश सहस्रनागाङ्के हस्त गोळ धिगमन्त्रहस्रजाळ सता पासुनीषोर विककाळ शरणागतारक्षितो क्षत्रिय धिक आश्रमधिक ग्राम जेधि नाहि सत्समागम धिक श्रोताधिकवक्ता सप्रेम नाहि कीर्तन सुभाषे धिग सम्पत्ति धिग सन्तवति द्विजनरक्षिणभजे उमापवति ते धिक नारी पापमति पतिव्रताजे नभ्ये मातापितयाङ्गीषणवीत धिगपुत्र वाङ्कलायरथ धिकशिष्य दो गुरु भक्त नभ्ये की मतबाधिपै गुरुचिधाङ्कुनीपदवि आतुलमहिमाविशेषनिरवि धिक पार्थिव दो न सोडवि सङ्कटिप्राणवीरिया भद्राविबोले उद्विग्न नीतुलैच्छिले देवीन करी बुढति उत्तम लग्न अथवा राज्यता न विभ्रमणे कातया लगिनस्त्रीहीणास स्त्रीहीणास कासया धन जन्मन्धासी दर्वण व्यर्शका च दाभुनि कासया उत्तम ग्रन्थ तरुणास संन्यासदेव अनुचीत ञ्जरे कवैलात्यन्त चाके लग्न जर्थ जयिषे तृषा क्रान्तासित घृतासुरासि मानन्धाक्षत राजन जथ राजनृत्यकासया ह्यालागि न लगीतुषे राज्यधन माधि श्रीरानोन रावणि रामालिनि घेवोन धिजभ्रती राजा च तत्त्वपाहि ब्राह्मण

माघे बलगे लिते क्षणा व्याघ्रेणीलि विप्रललन आतास्त्रि देवुनि ब्राह्मणा अग्निकाष्ठक्षिणनि विप्रागुढे सङ्कल्पकरुणि दानभितजिकीर्तिमालिनि विप्रगुप्तधाला ते च क्षणि राये अग्निकेतविला ज्वालाकालिल्या आकाशपन्थे मलस्नानकेलि रूपनाथे भस्मचरिले सर्वाङ्गाते रुद्राक्षधारण पैकेले आठभूमि श्रीगुरुचरण शिवमन्त्र शिव शुवा ध्यान प्रदक्षिणा कुरुणी दीन अग्निकुण्डा भवता जय जय सङ्गलकुमारङ्गा मदनान्तका भक्त भवभङ्गा विश्वव्यापका आराध्य लिङ्गा मेही मेगी तु सपासी कुजाता ते वेळी असम्भाव्य चेतला ज्वाला मायी तव ता कपाल मौलि अपर्णे सहित प्रकटला दश भुज पञ्च वदन कर्पूरगौरपञ्चदश नयन पञ्चविंशति तत् बाहून् पञ्चभूताङ्गे गढाचु भद्रायुषी हृदयी धरुणी सत्वर मणिकभया इच्छीत माघवर श्री थोर देखुनी देखुमि प्रकटसाधूमि भद्राभु बोली सदगति का अनिदित ते परीत ते लय कोणी हासिंदला गद मुखात वित्रतो मिथधा अनुतो जाग्रहित होऊन गीरो भवानी सजे भूना भक्तिपहावया निर्वाण धोजेही आम्ही प्रगटलो तुझीही हे कीर्तिमाली मनोनी उभीते ते क्षणे दीर्घसोमने बरसती रागचरणिलागतते शुभने गुणवन्ता अपेक्षित वरमागे याता ये वज्रबाहु पीता सुमती माता महासती पद्माकर गुणवन्त कैलासिनाबात्री रमवेत् इतों तथा यथार्थ तु समीपते तुल्या पार्श्वभागी सकळ हसोत स्वामी अक्षयी रढळ धागरि बोगे पयक्तेन धवल कीर्तिमालिनी तु मागाता तिमणि माता सिमन्तीनि पिता चित्रापुण्यखानि तुलसनि पराहूत अन्तिनि सूलपानि तास्तु मणि तु उभयतानि मागीतले तेना गर्व सर्वधितले माघे चित्तगुन्तले तुह् सर्वदा मगकीर्तिमालिनी समभेत दहासहस्रवर्षे पर्यन्त भद्रायुराजा गणित हरिश्चन्द्र तारिखे सकलि लिङ्गदेह अबीरालि दिव्यभिमानि कपालमौलि नेकधा लेध चित्रङ्गदशिमन्तीनि वज्रबाहु सुमतीराणि अभगी विमानारूढ भूमिनि कावलि शुभपद शाश्वत स्त्रीपुत्राङ्गमबेद बाकर भद्रायु सुकुमार धादुनी ज्ञा विमानधारुनि श्रीशङ्कर आकुल्याळविले हे भद्रायुवाख्यान परमयतोयक आयुश्ववर्धन ऐकता लिखिता गान विजयकल्याण सर्वदा हे आख्यान तु मनत ते सर्वदा बादी जयवन्त विजयधैर्यरत्यन्त कीर्तिवन्त सर्वथायि भद्रायुवाख्यान पुण्याग पदरचना हि बिल्दळि उमावल्लभावाहती भावगळे एकदतिसंसारि भद्रायुवाख्यान् कैलासवीरि रेकापारायणप्रदक्षिणा करि त्यासा बन्धतो मदनादि निष्पापकरी सर्वदा ब्रह्मानन्दासुखदायका श्रीधरवरदा कैलासनाय का भक्तकामकल्भद्रुमगळान्तका नयेति तर्का शिवलीलामृतग्रन्थप्रखण्ड ब्रत स्कन्दपुराणब्रह्मोत्तरखण्ड परिसोपसज्जनखण्ड अष्टमध्याजगोढः श्रीरस्तु श्रीसाम्बसदाशिवार्पणमस्तु